नाशाय सर्वदोषाणां ब्रह्मस्थितेरवाप्तये कर्तुं भगवतो भक्तिम् अस्य देहस्य लम्भनम् नाशाय सर्वदोषाणां ब्रह्मस्थितेरवाप्तये नाशाय सर्वदोषाणां ब्रह्मस्थितेरवाप्तये नाशाय सर्वदोषाणां ब्रह्मस्थितेरवाप्तये कर्तुं भगवतो भक्तिम् अस्य देहस्य लम्भनम् कर्तुं भगवतो भक्तिम् अस्य देहस्य लम्भनम् कर्तुं भगवतो भक्तिम् अस्य देहस्य लम्भनम् नाशाय सर्वदोषाणां ब्रह्मस्थितेरवाप्तये कर्तुं भगवतो भक्तिम् अस्य देहस्य लम्भनम् नाशाय सर्वदोषाणां ब्रह्मस्थितेरवाप्तये कर्तुं भगवतो भक्तिम् अस्य देहस्य लम्भनम् नाशाय सर्वदोषाणां ब्रह्मस्थितेरवाप्तये कर्तुं भगवतो भक्तिम् अस्य देहस्य लम्भनम्